శ్రీరామ జయ రామ జయ జయ రామ ప్రేక్షకులందరికీ మా హృదయపూర్వక నమస్కారాలు, స్వాగతం సుస్వాగతం. నీటి ప్రసారంలో మనం బీసీ ఛానల్ పైన అయితే ఇవాళ ప్రసారంలో నేను మీ కృతగా ఉంటాను మీ సేవలో. మీకు తెలిసినట్టుగానే పూర్వకాలం నుంచి మన తాత ముత్తాతలు ఎంతో ఘనంగా శ్రీరామ భజన మహోత్సవం ఏర్పాటు చేస్తూ ఉంటారు. అదే వైభవంతో పాటు అదే భక్తి భావాలతో పాటు మన మారిషస్ దేశంలో కూడా భక్తులందరూ రామ భజన మహోత్సవం ఏర్పాటు చేస్తూ ఉంటున్నారు మన ఈ కొత్త తరం. అయితే పడండి నేటి కార్యక్రమంలో శ్రీ ప్రసన్న వెంకటేశ్వర ఆలయంలో ఆనందించండి. दिशो दिशा प्रपन्नोऽहं वेङ्कटेशं कुशद्वीपनिवासिनं सप्तशैलस्वरूपं च सालग्रामविबुन्धरं विखनोर्चितपादाङ्घ्रिं विराट्रूपेण शोभितम् आपन्नार्तिहरं देवम् आदिमूर्तिं भजे निशम् आदिमूर्तिं भजे निशम्. वामे भूमिसुता पुरस्तु हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोर्वागव्याधिकोणेष्वपि सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलम्. श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि. ॐ रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः. अयं मुहूर्तः सुमुहूर्तो अस्तु. सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु. तदास्तु. ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तैङ्ग्रियगुं स्मरामि. यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतिध्रुवानि तिर्मतिर्मम. सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं. सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम्. येषां हृदिस्थो भगवान् मङ्गलागतनं हरिः. लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः. येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः. आपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूगो भूगो नमाम्यहम्. यस्यद्विरदवक्त्राद्याः पारिषद्याः परश्यतम्. विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये. पुत्राणामन्यक्लुप्तानां नेत्रं यच्च स्त्रीकृतं. श्रोत्रं वैखानसं वन्दे भगवत्कर्मसूचकम्. नारायणप्रिया यस्य माता चापि हरिप्रिया. ऋग्वादिमुनयः शिष्या तस्मै श्रीविखनसे नमः. ॐ श्रीलक्ष्मीनारायणाभ्यां नमः. श्रीमते विखनसे नमः. भृगुमरीचित्रगस्य वेभ्यो नमः. ॐ नमः सदसे नमः सदसस्पतये नमः सखीनां पुरोगानां चक्षुषे. नमो दिवे नमः पृथिव्ये. सप्रदसभां मे गोपाग. वेदसभ्या आसभासदः. तानिन्द्रियावतः कुरु. सर्वमायुरुपासदा. सर्वेभ्यः श्रीमहाभागवतजनेभ्यो नमः. ॐ अपक्रामन्तु भूतानि पिशाचाः प्रेतगुह्यकाः ये चात्र निवसन्त्येते देवता भुवि सन्ततम्. अपसर्पन्तु ये भूता भुवि संस्थिताः. ये भूता विघ्नकर्तारस्ते गच्छन्त्वाग्नगाहरेः. ॐ आसनमन्त्रस्य पृथिव्याः मेरो पृष्ठर्षिः सुतलं छन्दः श्रीकूर्मो देवता आसने विनियोगः. ॐ पृथ्वीत्वगादृता लोका देवी त्वं विष्णुनादृता त्वं च धारय मां देवी पवित्रं कुरु चासनम्. अशेषजगदाधारम् अनन्तं कूर्मरूपिणम् आसनस्य विशुद्ध्यर्थम् आत्मानन्तं भजे हरिम्.
ఓం అమ్మనంతాసనాయ నమః యం యోగాసనాయ నమః విం విమలాసనాయ నమః రం కూర్మాసనాయ నమః ఓం ఆచమ్య హస్తౌ ప్రక్షాళ్య ఓం ఆచమ్య కేశవాయ స్వాహ ఓం నారాయణాయ స్వాహ ఓం మాధవాయ స్వాహ ఓం గోవిందాయ నమః ఓం విష్ణవే నమః ఓం మధుసూదనాయ నమః ఓం త్రివిక్రమాయ నమః ఓం వామనాయ నమః ఓం శ్రీధరాయ నమః ఓం ఋషికేశాయ నమః ఓం పద్మనాభాయ నమః ఓం దామోదరాయ నమః ఓం సంకర్షణాయ నమః ఓం వాసుదేవాయ నమః ఓం ప్రద్యుమ్నాయ నమః ఓం అనిరుద్ధాయ నమః ఓం పురుషోత్తమాయ నమః ఓం అదోక్షజాయ నమః ఓం నారసింహాయ నమః ఓం అచ్యుతాయ నమః ఓం జనార్దనాయ నమః ఓం ఉపేంద్రాయ నమః ఓం హరగే నమః శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః ఓం ప్రణవస్య పరబ్రహ్మ ఋషిః దేవీ గాయత్రీశ్ఛందః పరమాత్మా దేవత ప్రాణాయామే వినియోగः ఓం భూః ఓం భువః ఓం శువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ ఓమాపో జ్యోతిరసోమృతం బ్రహ్మభూర్భవత్సువరోం బ్రహ్మభూర్భవత్సువరోం బ్రహ్మభూర్భవత్సువరోం. ఓం శ్రీ గోవింద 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 శ్రీ మహావిష్ణురాజ్ఞయ ప్రవర్తమానస్యాద్య బ్రహ్మణః ద్వితీయపరార్ధే స్వేదవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోః దక్షిణద్భాగే శ్రీ హిందూ మహాసముద్రमध्ये కుశద్వీపే మారిషస్దేశే లలోరా గ్రామే శ్రీ ప్రసన్న వెంకటేశ్వర స్వామినः దివ్యసన్నిధౌ अस्मिन् देशे व्यावहारिकचान्द्रमानेन प्रभवादिषष्टि संवत्सराणां मध्ये श्री विश्वावसुनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ आषाढमासे कृष्णपक्षे वासरः वासरस्थौ स्थिरवासरयुक्तायां शुभनक्षत्र उत्तराषाढादुपरि श्रवणनक्षत्रयुक्तायां शुभयोग-शुभकरणे वङ्करविषेन्विष्टायामस्यां द्वितीयायां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य अखिलेय प्रत्यनेककल्याणगुणाकरस्य अवाप्तसमस्तकामस्य निखिलजगदुद्भवस्थितिसंहारकारकस्य श्रियःपदेः पुरुषोत्तमस्य श्रीदेवी भूदेवी समेत श्रीप्रसन्नवेङ्कटेश्वरस्वामिनः प्रप्रथमसन्निधौ प्रप्रथम रामभजनकार्यक्रमाख्यं कर्मणि विशेषेण भगवदनुग्रहप्रसादसिद्ध्यर्थं श्रीसीतारामस्वामिनः परिपूर्णानुग्रहप्रसादसिद्ध्यर्थम् अस्मिन् देशे प्रजानां सर्वेषां सहकुटुम्बानां मनस्सङ्कल्पसिद्ध्यर्थम् आरोग्याभिवृद्ध्यर्थम् ऐश्वर्याभिवृद्ध्यर्थं यजमानस्य मनस्सङ्कल्पसिद्ध्यर्थम् एतदुम् आजन्मान्तं सनातनधर्म आचरणयोग्यतासिद्ध्यर्थम् आदोनिर्विघ्नपरिसमाप्त्यर्थं विश्वक्सेन आराधनं करिष्ये. ఓం విశ్వక్సేనం సకల విబుధ ప్రౌఢసైన్యాదినాదముద్రాచక్రే కరతలయుగే శంఖదండౌ దధానం మేఘశ్యామం సుపనిమకుటం పీతవస్త్రం శుభాంగంధ్యాగేద్దేవం విజితధనుజం సూత్రవత్యా సమేతం విశ్వక్సేనమశేషశిజ్జరమహాసేనాధినాథం చతుర్బాహుం శంఖసుదర్ణనే చ దదతం శక్తిం చ దండంకరైః శ్యామన్రత్నకిరీటకుండలధరం పీతాంబరాలంకృతం వందే సూత్రవతీసయా సహచరం వైవస్వదాశాముఖం. ఓం ఆగ్నేయో యస్మాద్యజామహే విశ్వేశతాత్వం మహితో శంభో వైరాజంతే సుహృతన్నిధత్తాం యామే సస్తాందనితాం దదాతు ఆయాతు భగవాన్ దివ్యోదాంతస్యాతో జనప్రియః పరిహిష్ట సర్వభక్తానాం సర్వదా ధనదోహరః సూత్రపతీజయా సహయోజితః పురం సహ దేవతాభిరనుమన్యతా ధర్మరదో నిత్యమృజుష్టానగామి శాంతం భగవంతం వో విశ్వక్సేనమావాహయామి శాంతమావాహయామి అమితమావాహయామి సూత్రవతీమావాహయామి సూత్రవతీజయా సహిత శ్రీ విశ్వక్సేనాయ నమః పుష్పేణ ఆసనం పరికల్పయామి. సూత్రవతీజయా సహిత శ్రీ విశ్వక్సేనాయ నమః పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి ఔపచారిక స్నానం సమర్పయామి పుణ్యపుష్పాన్ని సమర్పయామి. ఓం విశ్వక్సేనాయ నమః ఓం శాంతాయ నమః ఓం హరాయ నమః ఓం అమితాయ నమః
जयाय नमः सोत्रवदे जया सहित श्री विश्वक्सेनाय नमः नानाविध परिमलपत्र विशेष पुण्य पुष्पाणि समर्पयामि दिव्य श्री चन्दनं धारयामि परिमल धूपमाग्रापयामि इमे धूपा सर्विनो धूपा दिव्य धूपा शिवाः ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः विश्वक्सेनाय नमः धूपमाग्रापयामि दीपं दर्शयामि विष्णो कर्माणि पश्यत यतो अमृतानि पस्पते प्रत्यक्ष दीपं दर्शयामि धूपदीपानन्तरं फलोपहारान् निवेदयामि ओं नमो नारायणाय ओं नमो नारायणाय ओं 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 पानीयाचमनीयं समर्पयामि ताम्बूलं समर्पयामि नीराजनं दर्शयामि ओं विश्वक्सेनाय विद्महे वेत्रहस्ताय धीमहि तन्नः शान्तः प्रचोदयात् विश्वक्सेनाय नमः नीराजनं दर्शयामि श्रीमद्रमारमण गोविन्द गोविन्द ओम अनगाध्यान आवाहनादि त्रयोदशोपचार पूजया भगवान् सर्वात्मकः सोत्रवदे जया सहित श्री विश्वक्सेनाय नमः सुप्रीतः सुप्रसन्नो सुवरदो भवतु विश्वक्सेनस्य प्रसादं देवस्य पादकयोर्निक्षिपेत् यजमानस्य शिरसि धारयेत् सुधिः ओं शतमानं भवति शतायुः पुरुषस्य देहेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति ओम अथ पुण्याहं पंचावरान् श्रोत्रियानाहुगा विपूजयति आचार्यः कलकन्दारास्यत्यद्भिरापूर्या ओम धारा सप्तसुजमानसेषु सरत्सरित्सु परिपूरितेषु अपाविगृह्णन् प्रतिपादयिष्ये गृणोमि दत्तागं सुचरकं सुधर्मा इदवापश्यवा शिवतमा शान्ता शान्ततमा शिवा शिवतमा पूता पुण्यतमा मेध्या मेध्यतमा मृता मृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः सर्वतीर्थजलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायिनः ब्रह्मणा समृतं यच्च मन्त्रभूतं सुभावहं कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथीति विख्याता पञ्चगङ्गा प्रकीर्तिताः ॐ एते शतं वरुणगे सहस्रं यज्ञिकाः पासा विदधाः पुरुत्रा तेभ्यो न इन्द्रः सवितोद विष्णुर्विश्वे देवा मुञ्चन्तु मरुतस्वस्त्या अस्मिन् कुम्भे ॐ वरुणमावाहयामि प्रचेतसमावाहयामि रक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः इदमासनं वरुणाय नमः आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि वरुणाय नमः अर्घ्यं समर्पयामि वरुणाय नमः आचमनीयं समर्पयामि वरुणाय नमः औपचारिकस्नानं समर्पयामि वरुणाय नमः पुण्यपुष्पाणि समर्पयामि ओं वरुणाय नमः ओं प्रचेतसे नमः ओं रक्ताम्बरधराय नमः ओं यादस्पतये नमः नानाविध परिमलपत्र पुण्यपुष्पाणि समर्पयामि धूपमाग्रापयामि वरुणाय नमः विशेषदीपं दर्शयामि धूपदीपानन्तरं फलोपहारं शुद्धाचमनीयं समर्पयामि फलोपहारं निवेदयामि ओं नमो नारायणाय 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 नमः कश्मीरफलान् निवेदयामि मधुरसफलान् निवेदयामि पानीयाचमनीयं समर्पयामि ताम्बूलं समर्पयामि ताम्बूलार्धमक्षतान् समर्पयामि नीराजनं दर्शयामि ओं सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः नीराजनं दर्शयामि ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద स्वस्ति सुप्रोक्षितमस्तु अस्तु प्रजापति प्रियतां प्रजापतिः साम्यन्तु घोराणि साम्यन्तु पापानि साम्यन्त्वायितयः शुभानि वर्धन्तां शुभानि साम्यन्तु घोराणि साम्यन्तु पापानि साम्यन्तु ईतयः शुभानि वर्धन्तां शुभानि साम्यन्तु घोराणि साम्यन्तु पापानि साम्यन्तु ईतयः शुभानि वर्धन्तां शुभानि ॐ मतो देवावन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि तते पदम् समोरमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति यतो व्रतानि पस्पसे इन्द्रस्य यज्ञः सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरजाः दिवीव चक्षुरा ततम् तद्विप्रासो विपन्यवोचाग्रुवागुं सस्समिन्दते विष्णोर्यत् परमं पदम् द्रविनोदाद्रविनशस्त्रस्य द्रविनोदासुरस्य प्रियं द्रविनोदा वीरवती मिषन् द्रविनोदारा सते दीर्घमागुः सविता पश्चाता सविता परस्ता सविता धरात्ता
सविताधरात्तात् सवितानः सुवतु सर्वदा आतिं सवितानो रासतां दीर्घमागुः नमो नमो भवति जायमानो कीर्तिषसामेत्यग्रे भागं देवेभ्यो विददात्यागन् प्रचन्द्रमा स्थिरति दीर्घमागुः सुरञ्जीवस्यरदो वर्धमानसुतं हे मन्ताञ्चतमुपसन्तान् इन्द्राग्ने सविता बृहस्पतिस्य ताकुशाः विषेमं पुनर्दुः अस्तो देवा वसुवस्तोम्यागतस्रो देवी रजराश्रविष्टा ते यज्ञं पाञ्चरजसः परस्तात् संवत्सरेण मृदग्गस्वस्ति भद्रं कर्णे विष्णुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रा श्रीरुङ्गे स्तुष्टुवागं सस्तनोभिः देवदेव हितन्यदागुः सुतमिन्यसरदो अन्तिदेवायुत्रानश्चक्राचरसन्तनूना सोगत्र पितरो भवन्ति मानो मद्यारीरिषता युर्गन्तो अतिर्द्योरतिरन्तरिक्षमतिर्माता स पिता स पुत्रः स्वे देवादितिः पञ्चजनादितिर्जातमदितिर्जनित्वं सर्वे देवा प्रियन्ता सर्वे ऋषयः प्रियन्ता सर्वे ग्रहाः प्रियन्ता पुण्याहमस्तु अस्तु आयुष्यमस्तु अस्तु आरोग्यमस्तु अस्तु अविघ्नमस्तु अस्तु अचलमैश्वर्यमस्तु अस्तु यत्पापन्तप्रतिदमस्तु अस्तु यच्छ्रेयस्तदस्तु अस्तु शिवं कर्मास्तु अस्तु शिवपक्षोऽस्तु अस्तु शिवार्तवस्तु सन्तु शिवानि नक्षत्राणि भवन्तु भवन्तु सर्वकर्म समृद्धिरस्तु अस्तु सर्वधनधान्य सम्पूर्णमस्तु अस्तु यत्पुण्यनक्षत्रं तद्वत्कुर्मेदोपविशति यदा वै सूर्य उदेति अधनक्षत्रं नैति यावत् तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वेद यत्कारी स्यात् पुण्याः एव कुरुते ॐ भूर्भुवत्सुवरोम् अद्यमिगा पूर्वोक्त एवं गुणविशेषनिष्ठागामस्यां सुपतितौ अस्य देवदेवस्य भगवतो नारायणस्य श्रीहपतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य साधुजनप्रार्थना सार्थकीकरणवैभवोद्भासितस्य मुनिजनहृदगारविन्दरसिकस्य एतत् वलूराग्रामे भक्तजनसंरक्षणार्थम् अर्चावताररूपेण अवतीर्णस्य श्रीभूनीरासमेत श्रीप्रसन्नवेङ्कटेश्वरस्वामिनः प्रीत्यर्थं स्वामिनः विशेषदिव्यसन्निधौ प्रप्रथमेन क्रियमाण विशेष रामभजन महाकार्यक्रमाख्यञ्चकर्मणे विशेषस्थलसुत्यर्थं शालासुत्यर्थम् अहरहर सम्पादनाङ्ग द्रव्यसुत्यर्थं पुण्याः भगवद्देवजनकर्मणि पुण्याहं भवन्तो अब्रवन्तो पुण्याहं भवन्तो अब्रवन्तो पुण्याहं भवन्तो अब्रवन्तो पुण्याहं भवन्तो अब्रवन्तो स्वस्ति न इन्द्रो वृद्धस्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु भूर्भवत्सुवरोम् अद्यमगा पूर्वोक्त एवं गुणविशेषनिष्ठागामस्यां सुपतितौ श्रीभगवदाज्ञया भगवत्प्रीत्यर्थं श्री सीता लक्ष्मण हनुमत् परिवार समेत कोदण्डरामस्वामिनः प्रीत्यर्थं स्वामिनः एतत् मारिशस्देशे विशेषेण क्रियमाण रामभजनाख्यञ्चकर्मणि एतत् वलूराग्रामे वेङ्कटेश्वरदेवस्थाने प्रप्रथमेन करिष्यमाणः एतत् स्थलसुत्यर्थं शालासुत्यर्थम् अहरहर सम्पादनाङ्गवस्तुसुत्यर्थं विशेष पुण्याः भगवद्देवजनकर्मणि पुण्याहं स्वस्तिं भवन्तो अब्रवन्तो पुण्याहं स्वस्तिं भवन्तो अब्रवन्तो पुण्याहं स्वस्तिं भवन्तो अब्रवन्तो ॐ वृद्ध्यास्महं गैर्नमसोपसद्या मित्रं देवं मित्रधेयन्नो अस्तु सदञ्जीवेम शरदः सवीराः त्रीणि छन्दाकं त्रीणि सवनानि प्रत्यामेव तद्वीर्येषु लोकेषु प्रतिष्ठति ॐ भूर्भवत्सुवरोम् अद्यमगा पूर्वोक्त एवं गुणविशेषनिष्ठागामस्यां सुपतितौ श्रीभगवदाज्ञया भगवत्प्रीत्यर्थम् अस्यां सुपतितौ अस्य देवदेवस्य भगवतो नारायणस्य श्रीहपतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनीलासमेत श्रीप्रसन्नवेङ्कटेश्वरस्वामिनः प्रीत्यर्थं स्वामिनः विशेष दिव्यसन्निधौ विशेषेण क्रियमाण एतत् वैखानस भगवच्चास्त्रोक्तमार्गेण क्रियमाण विशेष रामभजन महोत्सवः किञ्चकर्मणि सायङ्काले विशेषस्थलसुत्यर्थं शालासुत्यर्थम् अहरहर सम्पादनाङ्ग वस्तुसुत्यर्थं सर्वाभ्युदयस्रार्थं पुण्याः भगवद्देवजनकर्मणि पुण्याहं वृद्धिं भवन्तो अब्रवन्तो पुण्याहं वृद्धिं भवन्तो अब्रवन्तो पुण्याहं वृद्धिं भवन्तो अब्रवन्तो वृद्धिः समृद्धिः पुण्याः समृद्धिः आपोहिष्टामगापवस्तानवोर्जेतदातना
महेरनागचक्षसे यो वश्यपदमोरहस्तस्य वाजगते अनः कुशतीरिव मातरः तस्मारङ्गमापभोगस्यक्षजागजन्वदा कापो जनगदाचनः ॐ प्राच्यान्दिशि देवार्त्विजो मार्दिगन्तान् दक्षिणागान्दिशि मासा पितरो मार्दिगन्तान् प्रतीच्यान्दिशि गृह पसवो मार्दिगन्तापदीच्यान्दिस्यापवोषदगो वनस्पतगो मार्दिगन्तामूर्ध्वागान्दिशि यज्ञसंवत्सर यज्ञपतिर्मार्दिगन्तामदोदरादरैर्नागेभ्यो मार्दिगन्ताम् ॐ अनोरणीयान् महतो महीयान् आत्मा गुहागान् निहितोऽस्य दन्तोः समकृतं पश्यति वीतसोपादादिप्रसादान् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चिषः समितः सप्त जिह्वाः सप्तमे लोकाकेषु चरन्ति प्राणा गुहासगान् निहिताः सप्त सप्ताः अतः समुद्रा गिरयश्च सर्वेऽस्मान् सिन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयो रसाश्च येनैकभूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवै कवीनां ऋषिर्विप्राणां महिषो मृगाणां सेनापुत्रानागस्पति धर्मनानागं सोमः पवित्रमत्येतिरेभन्नो ॐ वरुणागर्भः विश्वक्सेनागर्भः स्वाङ्कृतास विश्वकृद्विश्वेभ्यस्वेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यः स्वस्ति दक्षिणाकालः वरुणागर्भः विश्वक्सेनागर्भः ताम्बूलं समर्पयामि यथाशक्त्योपचारपूजां समर्पयामि वरुणागर्भः विश्वक्सेनागर्भः पुनः पाद्यमर्घ्यमाचमनीयं समर्पयामि सर्वोपचारान् समर्पयामि शोभनार्थं क्षेमाग पुनः आगमनाग च हिरण्यं विन्देयङ्गामस्वं पुरुषानहम् अश्वपूर्वान् रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वगे श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहोपह्वगे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नासगाम्यहम् ईश्वरीगुं सर्वभूतानां त्वामिहोपह्वगे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य महिश्रीस्रगतान्यसः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतव समे गृहे स्थापयामि पूजयामि सोमोर्वन्तमादकं सोमो वीरं कर्मण्यं ददातु साधन्यं विदज्यकं सवेगं विदुश्रवणन्यो ददातु तस्मै साङ्गं सागितं सावाहनं सशक्ति पुत्रपरिवारसमेतं नवग्रहमण्डले आग्नेय दिग्भागे चन्द्रग्रहमावाहयामि तद्दक्षिणे ॐ एते शतं वरुणगे सहस्रन्यज्ञयाप्पासाविददाः पुरुत्रा तेभ्यो न इन्द्रः सवितोत विष्णुर्विश्वे देवा मुञ्चन्तु मृतस्वस्त्या ॐ वरुणादिदेवता सहित चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि ॐ अग्निर्मूर्धादिवक्कगुत्पतिपृथिव्या अगम् अपागुण्रेतनगं सुजिन्वति साङ्गं सागितं सावाहनं सशक्ति पुत्रपरिवारसमेतं नवग्रहमण्डले दक्षिणदिग्भागे मङ्गलग्रहमावाहयामि तद्दक्षिणे ॐ सुब्रह्मण्यो बृहस्पते सुतागास्य पद्मगोनेः यस्यात्मा वहने वहति ॐ गुहादिदेवता सहित मङ्गलग्रहमावाहयामि स्थापयामि पूजयामि ॐ उद्बुद्ध्य स्वाग्ने प्रतिजागृक्येन मिष्टापूर्ते सगुंसृजेदामयं च पुनः कृण्वग्स्वापितरन्युवानमन्वातागुंसीत्वयितन्तमेतं साङ्गं सागितं सावाहनं सशक्ति पुत्रपरिवारसमेतं नवग्रहमण्डले ईशान्यदिग्भागे बुधग्रहमावाहयामि तद्दक्षिणे ॐ इदं विष्णुर्विचक्रमे त्रेदानददे पदं समूढमस्य भागुं
दूरे ओम विष्णुवदिदेवता सहित बुधग्रहमावाहयामि स्थापयामि पूजयामि ओम बृहस्पतेऽधिकदर्ग्योरः आद्यमद्विवातिकृतमज्जनेषु यद्दीर्घजवसर्तप्रजाततस्माभिरविनन्दे चित्रं साङ्गं सागिरं सावाहनं सशक्ति पुत्रपरिवारसमेतं नवग्रहमण्डले उत्तरदिग्भागे बृहस्पतिग्रहमावाहयामि तद्दक्षिणे ओम इन्द्रं प्रणगन्धं वपरिन्द्रग्वष्ट्रवन्तगुं सवितारमिन्द्रं ददातु चक्रस्सुकृतश्च लोकमिन्द्रं मन्ये पितरं मातरं च इन्द्रमदिदेवता सहित बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि ओम कर्माणि पश्यतगतो व्रतानि पस्पदे इन्द्रस्य यज्ञस्तका दीपं दर्शयामि धूपदीपानन्तरं फलोपहारान् निवेदयामि ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम नमो नारायणाय नमो नारायणाय ओम नमो नारायणाय नमः पानीयं समर्पयामि आचमनीयं समर्पयामि ताम्बूलं समर्पयामि नीराजनं दर्शयामि ओम मंगलाशासनपदैः मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतागास्तु मङ्गलम् आदित्याग च सोमाग मंगलाग बुधाग च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः श्री श्रीनिवास गोविंद लालरावास श्री वेंकटेश गोविंद ओम श्रीरामाय नमः ओम श्रीरामाय नमः ओम रामभद्राय नमः ओम रामभद्राय नमः ओम रामचंद्राय नमः ओम श्रीरामाय नमः ओम शाश्वताय नमः ओम श्रीरामाय नमः ओम राजीवलोचनाय नमः ओम श्रीरामाय नमः ओम श्रीमते नमः ओम श्रीरामाय नमः ओम राजेन्द्राय नमः ओम श्रीरामाय नमः ओम रघुपुंगवाय नमः ओम श्रीरामाय नमः ओम जानकी वल्लभाय नमः ओम श्रीरामाय नमः ओम जैत्राय नमः ओम श्रीरामाय नमः ओम जितामित्राय नमः ओम श्रीरामाय नमः ओम जनार्दनाय नमः ओम श्रीरामाय नमः ओम विश्वामित्रप्रियाय नमः ओम श्रीरामाय नमः ओम दान्ताय नमः ओम श्रीरामाय नमः ओम शान्ताय नमः ओम श्रीरामाय नमः ओम शरणत्राणतत्पराय नमः ओम श्रीरामाय नमः ओम वालिप्रमथन सत्यवाचे नमः ओम श्रीरामाय नमः ओम सत्यविक्रमाय नमः ओम श्रीरामाय नमः ओम सत्यव्रताय नमः ओम श्रीरामाय नमः ओम व्रतधराय नमः ओम श्रीरामाय नमः ओम सदा हनुमदाश्रिताय नमः ओम श्रीरामाय नमः ओम कौसलेयाय नमः ओम श्रीरामाय नमः ओम खरद्वंसिने नमः ओम श्रीरामाय नमः ओम विराधवध पंडिताय नमः ओम श्रीरामाय नमः ओम विभीषण परित्रात्रे नमः ओम श्रीरामाय नमः ओम हर कोदंड खंडनाय नमः ओम श्रीरामाय नमः ओम सप्तताल प्रभेत्रे नमः ओम श्रीरामाय नमः ओम दशग्रीव शिरोहराय नमः ओम श्रीरामाय नमः ओम जामदग्न्य महादर्पदलनाय नमः ओम श्रीरामाय नमः ओम ताटकांतकाय नमः ओम श्रीरामाय नमः ओम वेदांतसाराय नमः ओम श्रीरामाय नमः ओम वेदात्मने नमः ओम श्रीरामाय नमः ओम भवरोगस्य भेषकाय नमः ओम श्रीरामाय नमः ओम त्रिमूर्तये नमः ओम श्रीरामाय नमः ओम दूषणत्रिशिरोहन्त्रे नमः ओम श्रीरामाय नमः ओम त्रिमूर्तये नमः ओम श्रीरामाय नमः ओम त्रिगुणात्मकाय नमः ओम श्रीरामाय नमः ओम त्रिविक्रमाय नमः ओम श्रीरामाय नमः ओम त्रिलोकात्मने नमः ओम श्रीरामाय नमः ओम पुण्यचारित्र कीर्तनाय नमः ओम श्रीरामाय नमः ओम त्रिलोकरक्षकाय नमः ओम श्रीरामाय नमः
नमः ॐ श्रीरामाय नमः ॐ महादेवाय नमः ॐ श्रीरामाय नमः ॐ महाभुजाय नमः ॐ श्रीरामाय नमः ॐ सर्वदेवस्तुताय नमः ॐ श्रीरामाय नमः ॐ सौम्याय नमः ॐ श्रीरामाय नमः ॐ ब्रह्मण्याय नमः ॐ श्रीरामाय नमः ॐ तत्सर्वम् ॐ तत्पुरार्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्तगो रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तदा पापो ज्योतिरसोऽमृतं ब्रह्मपूर्भुवस्सुवरो अधैतं विष्णवे चरन्निर्वपति यज्ञो वै विष्णुः यज्ञगेवान्नथ प्रतिष्ठति श्रोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति वेङ्कटेशाय विद्महे त्रिपथनाथाय धीमहि तन्नः श्रीनिवास प्रचोदयात् श्रीभूषक्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो नीला प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् गरुद्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्र प्रचोदयात् जनकपुत्री च विद्महे रामपत्नी च धीमहि तन्नः सीता प्रचोदयात् रामानुजाय विद्महे ऊर्मिलानाथाय धीमहि तन्नो लक्ष्मण प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महि ॐ नमो भगवते वासुदेवाय मरुत परमात्मा परमागति परं ब्रह्म परं योगं परमात्मानं मन्ये चरन्यो अग्निर्हवन्नं वागवे मरुतो गणानां प्रथमः सप्तधानां मूर्धावायो अन्यमजरग्श्रियं होतारं वैरयन्त्वाहुरग्ने हव्यं मरुद्भ्यः सीतालक्ष्मण हनुमत् परिवार समेत कोदण्डरामस्वामिने नमः चामरैः बीजयामि किमुतास्माभिरग्नेस्तु मनुष्यैर्दृढात्मभिः तस्मान् विशेषार्चनागान्तु यदद्भूतमधोभरम् अनगा पूजगा विष्णोः प्रशान्तं सर्वमस्तु ते उपचारापदेशेन कृतान् हर हर मगः अपचारानि मान् सर्वान् क्षमस्व पुरुषोत्तम अनगाध्यान आवाहनादि यथाशक्त्योपचार पूजगा भगवान् सर्वात्मकः सीता लक्ष्मण हनुमत् परिवार समेत कोदण्डरामस्वामिने नमः सुप्रीतः सुप्रसन्नो सुवरदो भवतु नारायण नमस्तेस्तु करुणात्मं दयानिधे पाहि मां कृपया देव भक्तं ते भक्तवत्सला मम कर्मवशाच्चातु भक्त्यादिगुणार्णवम् ऋग्वादिमुनिभिर्मान्यं वन्दे श्रीविखनो मुनिम् सुग्रीवमित्रां परमापवित्रां सीताकलात्रां नवमेघगात्रां कारुण्यपात्रां शतपात्रनेत्रां श्रीरामचन्द्रां सततं नमामि श्रीरामचन्द्रां सततं नमामि श्रीरामचन्द्रां सततं नमामि श्रीरामचन्द्रां सततं नमामि संसारसारां निगमप्रचारां धर्मावतारां ऋतभूमिवारां सदा वीरिकारां शुकसिन्धुसारां श्रीरामचन्द्रां सततं नमामि श्रीरामचन्द्रां सततं नमामि श्रीरामचन्द्रां सततं नमामि श्रीरामचन्द्रां सततं नमामि
लक्ष्मीविलासां जगतां निवासां लङ्काविनाशां भुवना प्रकाशां भूदेववासां शरदिन्दुहासां श्रीरामचन्द्रां सततां नमामि श्रीरामचन्द्रां सततां नमामि श्रीरामचन्द्रां सततां नमामि श्रीरामचन्द्रां सततां नमामि मन्दरमालां वचनेरसालां गुणैर्विशालां हतसप्ततालां क्रव्यादकालां सुरलोकपालां श्रीरामचन्द्रां सततां नमामि श्रीरामचन्द्रां सततां नमामि श्रीरामचन्द्रां सततां नमामि श्रीरामचन्द्रां सततां नमामि वेदान्तगानां सकलेशमानां ऋतारीमानां त्रिदशप्रधानां गाञ्जेन्द्रयाणां विघटावसानां श्रीरामचन्द्रां सततां नमामि श्रीरामचन्द्रां सततां नमामि श्रीरामचन्द्रां सततां नमामि श्रीरामचन्द्रां सततां नमामि नीलशरीरां रणराङ्गधीरां विश्वेकसारां रघुवंशहारां गम्भीरनाथां जितसर्ववादां श्रीरामचन्द्रां सततां नमामि श्रीराम जय राम सीतापति राम नीकु वन्दनमय्या जय जय राम राम जय जय राम राम हरे राम गुणधाम अयोध्य रमणे राम दशरथनन्दन राम जय जय राम राम जय जय राम राम हिन्दूरा रमण हिन्दूरा राम
Rama
Hare
అవునండి ప్రేక్షకులారా, నేటి కార్యక్రమాన్ని మీరు చూసి మెచ్చుకున్నారని ఆశిస్తూ గుర్తుంచుకోండి, ఇంకొకసారి మనం ప్రసారం చేశాము రామభజన మహోత్సవం శ్రీ ప్రసన్న వెంకటేశ్వర ఆలయంలో భక్తులందరూ ఏర్పాటు చేశారు. అయితే ప్రేక్షకులారా, ఇంతటితో మీ కృతికకి సెలవు ఇవ్వండి. ఇంకో కార్యక్రమం దాకా నమస్కారం అండి. ఎల్లప్పుడైనా శ్రీ రాముడి దివ్య ఆశీర్వాదం మీ పైన ఉంటారని కోరుకుంటూ సెలవు ఇవ్వండి. నమస్కారం. జై శ్రీరామ్.